सूत्रमधिकृत्य अहं वच्मि। हरस्वनद्यापो नुट् द्विपदात्मकमिदं सूत्रं हरस्वनद्यापः इति पञ्चम्यन्तं पदं नुट् इति प्रथमान्तं पदं। हरस्वनद्यापः इत्यत्र समाहारद्वन्द्वसमासः। हरस्वश्च नदी च आप च इति हरस्वनद्याप, तस्मात् हरस्वनद्यापः। हरस्वनद्यापः नुट् अत्र अस्मिन् सूत्रे अङ्गस्य इति सूत्रम् अधिक्रियते। तस्य पञ्चम्यन्ततया विपरिणामः, तर्हि पञ्चम्यन्ततया विपरिणामो भवति तर्हि अङ्गात् इति भवति। तत्र हरस्वादिभिर्विशेष्यते विशेषणत्वात् येन विधिस्तदन्तस्य सूत्रेण तदन्त्यविधिः। तथा च आमि सर्वनाम्नः षुट् इत्यतः आमि इति अनुवर्तते। आमि इति सप्तम्यन्तं पदं वर्तते। तथा च हरस्वनद्यापः इति पञ्चम्यन्तं पदं वर्तते। हरस्वनद्यापः इति पञ्चम्यन्तं पदं दृष्ट्वा तस्मात् द्युत्युत्तरस्य इति परिभाषासूत्रम् उपतिष्ठते। तथा च आमि इति सप्तम्यन्तं पदं दृष्ट्वा तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषासूत्रम् उपतिष्ठते। तर्हि अत्र तस्मिन् इति निर्दिष्टे अस्य सूत्रस्य प्रवृत्तिः स्यात् उत वा तस्मात् द्युत्युत्तरस्य इति सूत्रस्य स्यात्। तर्हि उभयनिर्देशे पञ्चमी निर्देशो बलीयान् इति न्यायेन तस्मात् द्युत्युत्तरस्य इत्यस्य बलवत्वम् आगतं। तर्हि उभयनिर्देशो पञ्चमी निर्देशो बलीयान् इति न्यायेन पञ्चमी स्वस्मात् परां विभक्तिं षष्ठीं कल्पयति। तस्मात् द्युत्युत्तरस्य इत्यनया परिभाषया आमि सर्वनाम्नः षुट् इत्यतः अनुवृत्तमानस्य आमि इत्यस्य षष्ठ्यन्ततया विपरिणामः भवति। इत्यत आह मूले भट्टोजिदीक्षितेन हरस्वान्तात् नद्यन्तात् आबन्तात् अङ्गात् परस्यामो नुडागमः स्यात्। तथा च हरस्वनद्यापः इति पञ्चम्यन्तं पदं तत्र प्रमाणं नामी इति सूत्रम्। यदि हरस्वनद्यापः इति पञ्चम्यन्तं पदं न स्यात्, यदि षष्ठ्यन्तमेव स्यात्, तदा हरस्वनद्यापः अस्य अर्थः भविष्यति हरस्वान्तस्य नुडागमः स्यात्। तर्हि यथा रामाणाम् इति प्रयोगः, राम आम् इत्यवस्थायां हरस्वान्तस्य नुडागमः भविष्यति, तर्हि नामपरत्वाभावात् नामी इति सूत्रेण कदापि दीर्घः न भविष्यति। अतः नामी इति सूत्रं नामी अस्य सूत्रस्य वैयर्थ्यापत्तिः भविष्यति। अतः नामी इति सूत्रारम्भसामर्थ्यात् नामी इति निर्देशेन ज्ञायते हरस्वनद्यापः इत्यत्र हरस्वनद्यापः इति पञ्चम्यन्तं पदं वर्तते, न तु षष्ठ्यन्तं। तथा च अत्र हरस्वनद्यापो नुट् अत्र केचिद् वदन्ति हरस्वनद्यापो नुट् अस्मिन् सूत्रे हरस्वग्रहणं मास्तु, हरस्वनद्यापः इति योगविभागः, तत्र नद्यापः इति एकः योगः, तथा च नुट् इति अपरः योगः। नुट् इत्यस्य अर्थः भवति अङ्गात् परस्यामो नुडागमः स्यात्। तथा च तेन राम आम् इत्यवस्थायाम् अङ्गात् परः आम् वर्तते, तत्र नुडागमे कृते सति अट्कुप्वाङ्नुं विवायपि इति सूत्रेण णत्वे रामाणाम् अस्य प्रयोगस्य सिद्धिर्भवति। किन्तु नुट् इति योगसूत्रेण ग्रामण्यां हा हाम् इत्यत्र आपत्तिः आगच्छति। हा हा आम् ग्रामणी आम् इत्यत्र नुडागमः न भवति, किन्तु इदानीं स्यात्। अतः अतिव्याप्तिदोषः वर्तते। यतोहि अङ्गात् परः आम् वर्तते, अतः इत्यत्रापि नुडागमः भविष्यति। तर्हि रामाणां नदीनां रमाणाम् इत्यादौ नुट् इति सूत्रेणैव नुडागमः सिद्धः। तर्हि द्वितीयो योगः किमर्थं नद्यापः इति योगः? तर्हि सः नियमार्थं नियमः करोति दीर्घान्तस्य आमः नुडागमः दीर्घात् परस्य आमः नुडागमः स्यात् चेत् भवति तर्हि नद्यापः एव इति नियमः करोति। तेन हा हां
लिहा हा हां ग्रामण्यां दीर्घात् परः नास्ति, अर्थात् दीर्घात् परस्य नुडागमः स्यात्, आमः नुडागमः स्यात् तर्हि नद्यापः एव। हा शब्दः नदीसंज्ञकः नास्ति, तथा च न तु आबन्तः वर्तते। ग्रामणी शब्दः न तु नदीसंज्ञकः, ग्रामणी शब्दः नदीसंज्ञकः नास्ति, तथा च आबन्तः अपि नास्ति। अतः नदीसंज्ञकाभावात् आबन्तत्वाभावात् अत्र नुडागमः न भवति इति नियमेन व्यावृत्तिः भवति। किन्तु अपरम् उदाहरणं वर्तते तत्र लिहां दुहां। अनेन नियमः कृतः, दीर्घात् परस्य आमः नुडागमः चेत् भवति तर्हि नद्यापः एव। तर्हि लिहां दुहाम् इत्यत्र लियशब्दः हलन्तशब्दः, दुःशब्दः अपि हलन्तशब्दः वर्तते। तर्हि नुट् इति सूत्रेण पुनः नुडागमस्य प्राप्तिः वर्तते, किन्तु अत्र नियमेन व्यावृत्तिः न भविष्यति। तर्हि अत्र उत्तरपक्षी वदति यद् नुट् इति सूत्रं वर्तते तस्य अर्थः अङ्गात् परस्य आमो नुडागमः स्यात्। तर्हि सर्वत्र अनेनैव सूत्रेण नुडागमः भविष्यति, षण्णां चतुर्णाम् इत्यत्रापि। तर्हि षड्चतुर्भ्यश्च इदं सूत्रं व्यर्थं भविष्यति। अतः तत् सूत्रबलात् अत्र नियमः भवति, हलन्तात् चेत् भवति तर्हि षड्चतुर्णामेव नुडागमः। तेन लिहां दुहाम् इत्यत्र दोषः नास्ति। किन्तु यत्र नियमः भवति तत्र द्विविधं शास्त्रं भवति। तत्र एकं नियम्यशास्त्रम्, एकं नियामकशास्त्रं। यत्र अर्थात् नियम्यशास्त्रं नाम व्यर्थताप्रयोजकं शास्त्रं नियम्यशास्त्रं, व्यर्थीभूतं शास्त्रं नियामकशास्त्रम्। अत्र व्यर्थताप्रयोजकं शास्त्रं वर्तते नुट् इति शास्त्रं, व्यर्थीभूतं शास्त्रं वर्तते अत्र नद्यापः इति शास्त्रं। तथा च यत्र नियम्यनियामकभावः तत्र नियम्यशास्त्रीयोद्देश्यतावच्छेदकव्याप्यं नियामकशास्त्रीयोद्देश्यतावच्छेदकव्यापकञ्च यद्रूपं तद्रूपावच्छिन्नातिरिक्तत्वेन नियम्यशास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने सङ्कोचः भवति। अत्र नियम्यशास्त्रं नुट् इति शास्त्रं नियम्यशास्त्रीयोद्देश्यतावच्छेदकं वर्तते अङ्गाव्यवहितरोत्तरत्व आम्त्व, नियम्यशास्त्रीयोद्देश्यतावच्छेदकव्याप्यं वर्तते आम्, तथा च आम् व्याप्य। नियम्यशास्त्रं नुट् इति शास्त्रं नियम्यशास्त्रीयोद्देश्यतावच्छेदकं वर्तते दीर्घान् व्यर्थता वर्तते नुट् नद्यापः इति। हाँ, यतोहि नुट् इति सूत्रेणैव यद् नुट् इति सूत्रं वर्तते तस्य अर्थः अङ्गात् परस्य आमः नुडागमः स्यात्। तर्हि सर्वत्र इति अनेनैव योगेन नुडागमः सिद्धः। तर्हि द्वितीयो योगः किमर्थं कृतः? तर्हि द्वितीयो योगः किमर्थं? तर्हि सः नियमः करोति नद्यापः इति नुट् इति अनेनैव सूत्रेण सर्वत्र नुडागमः सिद्धः। तर्हि नद्यापः इति सूत्रं किमर्थं? तर्हि सः नियमः करोति हरस्व दीर्घात् परस्य नुडागमः चेत् भवति तर्हि नद्यापः एव। अतः अत्र नियम्यशास्त्रं नुट् इति शास्त्रं नियम्यशास्त्रीयोद्देश्यतावच्छेदकं अङ्गाव्यवहितोत्तरत्व आम्त्व नियम्यशास्त्रीयोद्देश्यतावच्छेदकव्याप्यं वर्तते आम्, तथा च नुट् इति शास्त्रं दीर्घा अंगाभ्यवहितोत्तर आम्त्व आम्त्व नियामकशास्त्रं वर्तते नद्यापः इति शास्त्रम् आम्त्व
यत्र अंगाद्वैतोत्तरस्य विशिष्ट आमत्वं नास्ति तत्रापि आमत्वम् अस्ति व्यापकमेव भविष्यति। तत्र अंगाद्वैतोत्तरस्य विशिष्ट आमत्वम् अस्ति तत्र सर्वत्र आमत्वम् अस्ति वा नास्ति? अस्ति। अस्ति एव। हाँ। अस्ति। यत्र अंगाद्वैतोत्तरस्य विशिष्ट आमत्वं नास्ति तत्रापि आमत्वम् अस्ति। व्यापकं कथम्? नियम्यशास्त्रम् अर्थवदिति तदीयोद्देश्यतावच्छेदकं धातुभिन्नत्वेषति प्रत्ययभिन्नत्वेषति प्रत्ययान्तदादिभिन्नत्वेषति अर्थवत्। अर्थवत्त्वं। हाँ। उद्देश्यतावच्छेदकं व्याप्यं किम्? अर्थवत्त्वं। पूर्वभागपद व्याप्तं भविष्यति। पूर्वभागपदघटितत्वम्। अत्र किमस्ति? अत्र तु भवति व्यापृत्यम् उच्यते। नियामकशास्त्रे वदतु। नियामकशास्त्रं नद्यापः इति शास्त्रं नियामकशास्त्रीयोद्देश्यतावच्छेदकं वर्तते। नद्याबन्ताङ्गाव्यवहितोत्तर आम्त्व उद्देश्यतावच्छेदकं। हाँ। नियामकशास्त्रीयोद्देश्यतावच्छेदकव्यापकं वर्तते दीर्घान्ताङ्गाव्यवहितोत्तर आम्त्व व्यापकं वर्तते। उद्देश्यतावच्छेदकं वर्तते नद्याबन्ताङ्गाव्यवहितोत्तर आम्त्व। हाँ। व्याप्यम् आम्त्व। व्यापकम् अस्ति सर्वत्रापि व्याप्यं भविष्यति। व्यापकमेव भविष्यति आम्त्वं। लिहाम् इत्यत्रापि आम्त्वम् अस्ति। चतुर्णाम् इत्यत्रापि आम्त्वम् अस्ति। रामाणाम् इत्यत्रापि आम्त्वम् अस्ति। सर्वत्रापि आम्त्वम् अस्ति। अङ्त्वम् अङ्गात् किं वक्तव्यं? यत्र नियम्यशास्त्रीयोद्देश्यतावच्छेदकावच्छिन्नादिरिक्तत्वेन संकोचः करणीयः तादृशः तत्र मध्यमरूपः तत्र स्वीकरणीयः। एतावत्पर्यन्तमेव जातमस्ति। इदानीं सङ्घटनम् अनेन सम्यक्तया न विधीयते। तो आमत्वं व्यापकं न भविष्यति। व्याप्यं न भविष्यति। व्यापकमेव भविष्यति। व्यापकं तत्र लिखितं नद्यापः इति नियामकशास्त्रं नियामकशास्त्रीयोद्देश्यतावच्छेदकं वर्तते नद्याबन्ताङ्गाव्यवहितोत्तर आम्त्व तस्य व्यापकं वर्तते दीर्घान्ताङ्गाव्यवहितोत्तर आम्त्व तस्य नियम्यशास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने दीर्घान्तातिरिक्तत्वेन संकोचः भवति। दीर्घातिरिक्तत्वेन दीर्घ नद्याबन्तातिरिक्त अंगात् हरस्यामो नुडागमः एवं भवति। संकोचः कुत्र क्रियते? नियम्यशास्त्रीयोद्देश्यतावच्छेदकावच्छिन्नं। नियम्यशास्त्रीयोद्देश्यतावच्छेदकावच्छिन्नं वर्तते अंगाव्यवहितोत्तर आम्त्व तत्र संकोचः भवति। हाँ। संकोचः का नियामकशास्त्रीयोद्देश्यता नियामकशास्त्रीयोद्देश्यतावच्छेदकावच्छिन्नं वर्तते नद्याबन्ताङ्गाव्यवहितोत्तर आम्त्वम्। व्यापकं जी दीर्घान्ताङ्गाव्यवहितोत्तर आम्त्वं तत् सम्यक् अस्ति। अर्थात् दीर्घान्ताङ्गाव्यवहितोत्तरत्वविशिष्ट आम्त्वातिरिक्तत्वेन विशिष्ट आम्त्वावच्छिन्ने संकोचः तत्र तु इदानीं सम्यक् अस्ति। किन्तु नियम्यशास्त्रीयोद्देश्यतावच्छेदे व्याप्यं किमस्ति? व्याप्यं किमस्ति? व्यापकं किमस्ति इति तत्र चिन्तनीयं। संकोचस्तु सम्यक् अस्ति। संकोचस्तु भविष्यति। षड्रूपाणि इदानीं न जातानि। षड्रूपाणि न जातानि। तत्र संकोचः भवति। हाँ। दीर्घातिरिक्तत्वेन अंगात् परस्य आमः नुडागमः भवति। तर्हि दीर्घये शब्दाः नद्यावन्तशब्दाः तत्र नुडागमः न सिद्धः। अतः तत्र नद्यापः इति यत् पृथक् सूत्रं तद् नियमः करोति दीर्घान्तात् चेद् आमः नुडागमः चेत् तर्हि नद्यापः एव। तेन परन्तु
हा तेन लिहां दुहाम् इत्यादौ ते नियमः भवति, किन्तु एतादृशनियमस्वीकारे तत्र मतिशब्दः वर्तते, अतिखट्वशब्दः वर्तते, तत्र दोषः आगच्छति। यद् मतिशब्दः सः नदीसंज्ञकः वर्तते, तत्र नुडागमः भवति, तथा च अतिखट्वशब्दः आबन्तः वर्तते, तत्रापि अतिखट्वानां भवति, तत्रापि नुडागमः भवति। यदि एतादृशः नियमः स्वीक्रियते तर्हि मतिशब्दः दीर्घात् परस्य आमानुडागमः चेत् तर्हि नद्यापः एव। हाँ, दीर्घान्त नास्ति, मतिशब्दः दीर्घान्त नास्ति, तथा तत् दीर्घान्ताभावे संज्ञा कथमस्ति? दीर्घान्ताभावे तत्र किति ह्रस्वस्य विकल्पे न भवति। तर्हि तत्र नियमः भवति, दीर्घात् परस्य आमः नुडागमः चेत् भवति तर्हि नद्यावन्तादेव। तर्हि यद् मतिशब्दः सः दीर्घशब्दः नास्ति, अतिखट्वशब्दः अपि दीर्घशब्दः नास्ति, अतः मतिशब्दात् नुडागमः भवति, अतिखट्वशब्दादपि नुडागमः भवति, किन्तु इदानीं न स्यात्, यतोहि नियामकशास्त्रीयोद्देश्यतावच्छेदकव्यापकत्वस्य अभावात्। व्यापकं वर्तते दीर्घान्ताङ्गाव्यवहितोत्तर आम्त्वं, तस्य अभावात् अत्र नुडागमः न भविष्यति। अतः तत्र नद्यापः अस्य पृथक् सूत्रस्य तत्र विपरीतनियमः भवति। स्त्रीलिङ्गवाचकाव्यवहितोत्तर आम्त्वस्य स्त्रीलिङ्गवाचक तत्र वैपरीत्येन नियमः भवति। स्त्रीलिङ्गवाचकाव्यवहितोत्तर आम्त्वस्य नुडागमः चेत् भवति तर्हि नद्यापः एव। तर्हि मतिशब्दः स्त्रीलिङ्गवाचकः शब्दः, अतिखट्वशब्दः अपि स्त्रीलिङ्गवाचकः शब्दः, तर्हि तत्र नुडागमः सिद्धः। किन्तु यद् मतिशब्दः सः स्त्रीलिङ्गवाचकः वर्तते, किन्तु तस्य मति आम् इत्यवस्थायां तस्य नदीसंज्ञा न भवति। तथा च यद् अतिखट्वशब्दः तत्र सिद्धः, किन्तु मतीनाम् इत्यत्र नुडागमः इदानीं न भविष्यति। यदि विपरीतेन नियमः क्रियते, स्त्रीलिङ्गवाचक अङ्गाव्यवहितोत्तर आम्त्वस्य नुडागमः चेत् भवति तर्हि नद्यापः एव। यदि एतादृशः नियमः क्रियते तर्हि मतीनाम् इत्यत्र नुडागमः भवति, किन्तु इदानीं नुड अनापत्तिः भविष्यति। तर्हि इति केचित् वदन्ति तद् असत्, यतोहि यदि एतादृशः नियमः क्रियते स्त्रीलिङ्गवाचकाव्यवहितोत्तर आम्त्वस्य नुडागमः चेत् भवति तर्हि नद्यापः एव। तर्हि कुमारी इव आचरति, ब्राह्मणम् इव आचरति इति कुमारी हाँ, केवलं कुमारी। हाँ, कुमारी इव आचरति, कुमारी। हाँ, नास्ति, वनिता शब्दः। हाँ, वनिता शब्दः अपि आवन्तः अस्ति, सः अपि स्त्रीलिङ्गवाचकः नास्ति। यत् कुमारी शब्दः सः पुल्लिङ्गः अस्ति, सः अपि स्त्रीलिङ्गवाचकः नास्ति। तर्हि इत्यत्र कुमारीणाम् इत्यत्र नुडागमः भवति, किन्तु इदानीं नुडागमः न भविष्यति। तर्हि यद् स्त्रीलिङ्गातिरिक्तत्वेन नियम्यशास्त्रीयोद्देश्यतावच्छेदकावच्छिन्ने यत् सङ्कोचः कृतः तदपि न वक्तुं शक्यते, यतोहि कुमारीणाम् इत्यत्र नुडागमः भवति, तत्र नियामकशास्त्रीयोद्देश्यतावच्छेदक अभावात् व्यापकत्वस्य अभावात् तत्र नुडागमः न भविष्यति। अतः तत्र दीर्घातिरिक्तत्वेनैव तत्र सङ्कोचः भविष्यति। मतीनाम् अस्यापि प्रयोगस्य सिद्धिर्भविष्यति, यतोहि मतिशब्दः दीर्घः नास्ति, दीर्घशब्दः नास्ति मतिशब्दः। अतः तत्र नदीसंज्ञा अपि न भवति, तर्हि स्वतः एव बाधकाभावात् तत्र मतीनामिति प्रयोगस्य सिद्धिर्भविष्यति। तथा च यदि
मतीनाम् अपरम् उदाहरणं मतीनाम् अतिखट्वानां अतिखट्वानां तर्हि अत्र नदीसंज्ञा न भवति अतः बाधकाभावात् इदानीं यदा सङ्कोचः क्रियते तदा केन अंशेन अत्र नुडागमः श्रुतं ह्रस्वः अस्ति एव नहि नद्यापि नुड् अस्ति तेन सङ्कोचः क्रियते नुटि नुटि सङ्कोचः क्रियते खलु नुट् कः नुट् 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 सूत्रम् नुट् नद्यापः नुड् इत्येव सूत्राकारः कथं भविष्यति भवति तर्हि अत्र स्वान्तात् अङ्गात् नुट् भवति कदा तत् नियमः भवति अग्रे नियमः वर्तते किं नियमः स्त्री पूर्वं नियमः कृतः दीर्घात् परस्य आमः नुडागमः चेत् भवति तर्हि नद्यापः एव तदनन्तरं नियमः भवति स्त्रीलिङ्गवाचकाव्यवहितोत्तर आम्त्वस्य नुडागमः चेत् भवति तर्हि नद्यापः एव आमः नुडागमः चेत् भवति तर्हि नद्यापः एव तेन किं भवति मतीनाम् इत्यत्र अस्य प्रयोगस्य सिद्धिर्न भवति न भविष्यति तर्हि इति केचित् वदन्ति इति तत्र लिखितं तर्हि तद् असत् इति पक्षम् आश्रित्य तद् असत् तद् असत् तर्हि नियमः कृतः स्त्रीलिङ्गवाचकाव्यवहितोत्तर आमः नुडागमः चेत् भवति तर्हि नद्यापः एव तर्हि कुमारीणाम् इत्यत्र नुडागमः भवति कुमारी इत्यत्र स्त्रीलिङ्गवाचकत्वाभावात् तत्र नुडागमः न भविष्यति अतः तत्र स्त्रीलिङ्गातिरिक्तत्वेन यत् सङ्कोचः क्रियते तद् न वक्तुं शक्यते एव अतः यत् पूर्वं नियमः यत् पूर्वोक्तनियमः वर्तते दीर्घातिरिक्तत्वेन यत् सङ्कोचः कृतः यदि तत्र नियमः क्रियते तदा मतीनाम् अस्य प्रयोगस्य सिद्धिर्भविष्यति तथा च दीर्घात् परस्य आमः नुडागमः चेत् भवति तर्हि नद्यापः एव हलन्तात् न भविष्यति यतोहि षट्चतुर्भ्यश्च यत् सूत्रं वर्तते नुट् इति सूत्रेणैव सर्वत्र नुडागमः सिद्धः तर्हि मतीनाम् इत्यत्र दीर्घातिरिक्तत्वेन सङ्कोचः कृतः तर्हि अर्थः दीर्घात् परस्य नुडागमः आमः नुडागमः चेत् नद्यापः एव अनेन उक्तं यदि दीर्घात् चेत् तर्हि नद्यापः दृष्ट्वा सर्वत्र सजातीयं विजातीयं न व्याकृति किं हरस्वग्रहणं प्रत्याख्यातं तत्र आङ्गे व्यावृत्तेः फलं विष्णुपायतरणं दीर्घात् चेत् नद्यापः विष्णुपायतं नद्यापः तर्हि अत्र तत्र लिखितं पूर्वं नियमः स्वीकृतः भवत्या गुरु कदा गच्छति महोदयस्य अस्माकं यत् छात्राः तर्हि अतः द्वितीये पूर्वोक्तनियमः वर्तते दीर्घात् परस्य आमः नुडागमः चेत् भवति तर्हि नद्यापः एव इति तर्हि हरस्वग्रहणं किमर्थं तर्हि व्यर्थं तर्हि यद् पूर्वं नियमः स्वीकृतः दीर्घात् परस्य नुडागमः चेत् भवति तर्हि नद्यापः एव तदनन्तरं नियमः स्वीकृतः स्त्रीलिङ्गवाचकाव्यवहितोत्तर आम्त्वस्य नुडागमः चेत् भवति तर्हि नद्यापः एव तर्हि पूर्वोक्तद्वये नियमस्वीकारे गौरवं वर्तते अतः हरस्वग्रहणम् आवश्यकम् नियमे नहीं कंठताल वा विघात गौरव में आदर्तव्यम न मनोव्यापार राजा ज्ञात तत्र मनोव्यापार अधिकार नियमद्वये मनोव्यापार एक हरस्पदं न दीयं भविष्यति परन्तु मनोव्यापार महान् तत्र मनोव्यापारः अत्र मनोव्यापारः इति कृत्वा अत्र हरस्वग्रहणम् आवश्यकम् हरस्वनद्यापो नुट् नद्यन्तः उदाहरणं किमस्ति नदीनां नद्य आवन्तस्य रमाणां नदी आप नद्यन् आवन्त ह्रस्वान्तस्य रामाणां जी तदेव उदाहरणं केवलं अन्यत् नास्ति किमपि रामाणातिरिक्तं किमपि नास्ति
हरिनामस्ति वा न अस्तु हरिनामस्ति अस्तु इकारः ह्यस्वः अस्ति अत्र हा कस्य ह्रस्वसंज्ञा भवति ह्रस्वसंज्ञा केन सूत्रेण क्रियते तस्मिन् जातास्ति सर्वं पठितु ह्रस्वसंज्ञा विधायकं सूत्रं किं ह्रस्वसंज्ञा केन सूत्रेण क्रियते ह्रस्वः ह्रस्वसंज्ञा ह्रस्वसंज्ञा न विधीयते ह्रस्वसंज्ञा न विधीयते कथ्यते ह्रस्वसंज्ञा न अहं पृच्छामि ह्रस्वसंज्ञा विधायकं सूत्रं किम् अवगम्यते एतत् हिंदी भाषायां वदतु मैं पृष्टं ह्रस्वसंज्ञा विधायकं सूत्रं किम् ह्रस्वसंज्ञा विधायक सूत्र कौन सा हिंदी में सूत्र सीखने वाला होगा कौन सूत्र है संज्ञा विधायक आएगा ठीक है उकालो धीर श्रुता नायादि सर्वं पठितम् आचार्य छाया मोहन पठति सर्वं विस्मृतं भाषा प्रत्येकं हन्ति तदनु साधयति महापरिच्छायाम् आगतः हन्ति साधयतु जनन्ति भवति न तद्वत् एतत् स्थितिः तत् बहु लघुभूतमस्ति तत्तु कश्चन पठति तर्हि यदा स्वप्ने तदा हि वदति ह्रस्वसंज्ञा विधायकं भवति अन्यत् ह्रस्वनद्यापुनोत् अत्र नद्या आपदेन कस्य कस्य ग्रहणमस्ति आपः आप चाप डाप आप जाप डाप ग्रहणमस्ति नदी संज्ञा विधायकं सूत्रं किं व्युत्तराख्यो नदी अपरं गीति ह्रस्वश्च अपरं वामी वामी आमा दिवस वामी स्त्री शब्दस्य स्त्री शब्दस्य न तु पुल्लिङ्गस्य विकल्पेन स्त्रीलिङ्गस्य नित्य अपरं क्या चिन्ता नास्ति इदानीं तर्हि ध्यानं देयमस्ति सावधानतया भवितव्यमस्ति सर्वं जानन्नपि नायाति सावधानतया भवितव्यं गच्छतु कश्चित् अस्ति प्रश्नः न